एवं यथा अस्माकं परंपरा वर्तते यत् कस्यापि कार्यस्य शुभारंभः मंगलाचरणेन क्रियते, अतः मंगलम् अहं स्वयमेव आचरामि। ओम विश्वानि देव सवितुर्दुरितानि परासुव यत्पत्रं तन्न आसुव। ओम जज्जाग्रतो दूरमुदैति दैवन्तो सुप्तस्य तथैवैति तूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन् तन्मे मनः शिव संकल्पमस्तु। हरिः ओम। इदानीं स्वागतगीताय श्री सुबोध कुमार भागवती महोदय निवेदयामि यत् ते स्वागतगीतं प्रस्तुवन्तु इति। नमो नमः। अधिकारिक निर्वहण इति पुस्तकं संस्कृतिसंहिता अस्ति। तस्मात् ग्रन्थात् अहं स्वागतगीतं परिवेषणं करिष्यामि। स्वागतं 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 सुस्वागतं स्वागतं सुस्वागतं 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 सुदीपं भारतैश्वर्यसुसंतनं नहि भूमिते सत्रतः सुसंतनं स्वागतं सुस्वागतं स्वागतं सुस्वागतं स्वागतं सुस्वागतं स्वागतं सुस्वागतं। स्वागतं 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 स्वागतं
नमो नमः। धन्यवादाः महोदयः भवतां स्वागतगीतप्रस्थापनाय। इदानीम् अहम् अभिनवशुक्लवर्यम् आह्वयामि यत् ते अस्माकम् अतिथीनां परिचयं कारयन्तु। सभा में स्वागतभाषणाय सभा के मुख्य अतिथि प्रोफेसर मुरली मनोहर पाठक, कुलपति श्री लाल बहादुर शास्त्री, राष्ट्रीय संस्कृत विद्यापीठ, विशिष्टातिथि परम पूज्य ताऊजी आचार्य उमाकांत शुक्ल जी, सभा के अध्यक्ष पितृतुल्य एवं परमादरणीय चाचा जी पंडित विष्णुकांत शुक्ल जी, आचार्य दंडपाणी, डॉक्टर सुबोध कुमार मिश्र, देववाणी परिषद के महासचिव डॉक्टर ऋषिराज पाठक, ग्रंथ के संपादक एवं वैदिक गण के अध्यक्ष श्री वत्स द्विजराज शर्मा जी, डॉक्टर अरविंद कुमार तिवारी जी, हार्वर्ड विश्वविद्यालय से डॉक्टर राधा ब्रिंडलमन, डॉक्टर माणिक ठकार, आचार्य कृष्णन एवं सभा में उपस्थित सभी गणमान्य और इस सभा के कारण प्रोफेसर आचार्य श्री माधव देव पांडे जी। देवाणी परिषद एवं वैदिक गण के संयुक्त तत्वावधान में आयोजित प्रोफेसर माधव देश पांडे जी के अभिनंदन ग्रंथ माधव महिमा के लोकार्पण समारोह में हम आप सभी महानुभावों एवं विद्वज्जनों का देववाणी परिषद की ओर से स्वागत करते हैं और अभिनंदन करते हैं। आगे के कार्यक्रम के लिए मैं संचालक महोदय से अनुरोध करता हूं कि वो जी इदानीं क्रमप्राप्तं श्री ऋषिराज पाठकवर्यं निवेदयामि यत् ते प्रास्ताविकं प्रस्तुवन्तु। नमोस्तु सर्वेभ्यः सर्वाभ्यश्च। अस्य ऋषिराज पाठकस्य प्रणामाः सन्तु। यथा भवन्तः भवत्यश्च जानन्ति यत् अद्य अयं कार्यक्रमः आचार्याणां माधव देशपाण्डे वर्याणां समभिनन्दन कार्यक्रमः वर्तते। एतेषाम् आचार्याणाम् अभिनन्दनम् आलक्ष्य एकः ग्रन्थः समुपक्लिप्तः माधव महिमा इत्याख्यः विषयमिममवलम्ब्य प्रवर्तमानशताब्दस्य 22 वर्षे मार्च मासस्य 14 हनि अन्तर्जालीये कविसम्मेलने, यस्मिन् कविसम्मेलने आचार्याणां माधव देशपाण्डे वर्याणां जन्मदिवसः केन्द्रितः आसीत्, तस्मिन् कविसम्मेलने अस्माकम् आचार्यैः, देववाणी परिषदः अध्यक्षैः, पद्मश्री सम्मानितैः श्री रमाकांत शुक्ल वर्यैः इयं संकल्पना कृतासीत् यत् आचार्याणां माधव देशपाण्डे वर्याणां 75तमं जनिदिनम् आलक्ष्य माधव महिमाख्यः कश्चित् ग्रन्थः प्राकाश्यम् उपयातु इति धिया आचार्यैः यत् किमपि संकल्पितमासीत्, इदानीं देववाणी परिषदा तदनुष्ठितम्। श्री वत्स देशराज शर्मा एतस्य माधव महिमा इत्याख्यस्य ग्रन्थस्य वर्तते संपादकः, यशस्वी संपादकः अयं जनः। एतेन वर्षद्वयावधिकाले एतस्य ग्रन्थस्य सुतरां सम्पादनं कृतम्। अद्य कर्मद्वयमस्माभिरनुष्ठीयते। आचार्याणां माधव देशपाण्डे वर्याणाम् अभिनन्दनं, पुनश्च तत् समभिनन्दनग्रन्थस्य माधव महिमा इत्याख्यस्य लोकार्पणं च। इदानीं देववाणी परिषत् एतत् कर्मणः अनुष्ठानं कुर्वती नितान्तं प्रसादमनुभवति। अस्माकं गुरुवर्याः आचार्य रमाकांत शुक्लाः इदानीं भूलोके न सन्ति, तथापि तेषां कामना अद्य पूर्तिं याति इति धिया अस्माकं देववाणी परिषत् प्रसादम् अनुभवति। वयं सर्वेपि आचार्याणां पुत्राः तच्छिष्याश्च अद्य प्रसन्नतां वयम् अनुभवामः।
आचार्याणां श्रीमतां माधवदेशपाण्डे वर्याणाम् अद्य अस्मिन्नवसरे देववाणी परिषत् पक्षतः भूयो भूयोभिनन्दनं। तेषां समभिनन्दनग्रन्थस्य माधवमहिमा इत्याख्यस्य प्रकाशनावसरे लोकार्पणावसरे च पौनः पुन्येन भूयांसि अभिनन्दनानि सन्ति। अस्माकं मध्ये विराजमानाः आचार्याः माधवदेशपाण्डेवर्याः शास्त्रचिन्तकाः विद्वांसः कवयः प्रसादगुणोपेताः कवयः सन्ति। इमे सहृदयाः अपि सन्ति, सरलहृदयाः अपि सन्ति, सज्जनाः अपि सन्ति। एतेषां सतां विदुषां च अस्माभिः यः मणिकाञ्चन संयोगः समवाप्तः असौ अस्माकं सौभाग्येन एव वर्तते। यथा मनुस्मृतौ कथितमस्ति यत् विद्वद्भिः सेवितः सद्भिर्नित्यमद्वेषरागिभिः हृदयेनाभ्यनुज्ञातो यो धर्मस्तं निबोधत। यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनु वर्तते इति अस्माकं धर्मशास्त्रीयं वचनम् आश्रित्य अस्माभिः एतत् कथयितुं शक्यते यत् अद्य आचार्याणां माधवदेशपाण्डेवर्याणाम् एव अभिनन्दनं नास्ति। अद्य अभिनन्दनं वर्तते संस्कृतभाषायाः, संस्कृतकवीनां, संस्कृतविदुषां, सज्जनानाम्, अस्माकं भारतीयसंस्कृतेः, अस्माकं भारतीयपरम्परायाश्च। अत्रावसरे अहं पुनः देववाणी परिषत् पक्षतः सर्वान् प्रति सर्वाश्च प्रति धन्यवादान् कार्तज्ञं च प्रकटयामि। पुनः आचार्याणां माधवदेशपाण्डेवर्याणां दीर्घायुष्यम् अहं कामये। धन्यवादाः, प्रणामाः सन्तु। धन्यवादाः आचार्य ऋषिराज पाठक महोदय भवताम्। इदानीं सम्पादकीयं वक्तव्यम् उपस्थापनाय श्रीवत्सदेशराज महोदयाः प्रार्थ्यन्ते।
समन्वयकमहोदयानां कार्तज्ञं प्रकाशयामि। इदानीम् अधिमाधवं डॉक्टर अरविंद कुमार तिवारी महोदय। एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यः स्वयं कृत्तिवासाः कान्ता सम्मिश्रदेहोऽप्यभिषयमनसां यः परस्ताद्यतीनाम् अष्टाभिर्यस्य कृष्णं जगदभितनुर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। परम सम्माननीयाः अस्य कार्यक्रमस्य समर्चनीय पुरुषाः माधव देशपांडे महोदयाः, अस्माकं समेषाम् अभिनन्दनीयाः यशस्विनः कुलपतिवराः प्रोफेसर पाठक महोदयाः, अस्माकं विशेषतः श्रद्धेयाः अन्ये भवन्तः देशात् विदेशेभ्यश्च समागताः महनीयाः विद्वांसः विदुष्यश्च अहं सर्वासां वा नामग्रहम् इदानीं कर्तुं न शक्नोमि। अस्माकं मित्रमणिः ऋषिराज पाठक महोदयः अपि सर्वैः अपि इदानीम् अयं कार्यक्रमः महता उल्लासेन उत्साहेन क्रियमाणः वर्तते। अवश्यमेव कथं न अस्माकं शास्त्रीया इयं परम्परा माधवः अर्चनीयः। अस्माभिः बहु पूर्वमेतत् सर्वमपि गुरुवर्याणां मुखारविन्दादपि श्रुतमासीत्। तेषां या पत्रिका अर्वाचीन संस्कृतं नाम्ना इदानीं प्रकाश्यते तत्रापि भवतां काव्यं, मन्ये अस्माकं साहित्य अकादमी द्वारा प्रकाशिता या पत्रिका संस्कृत प्रतिभा तत्रापि भवदीया कविता अनेकधा पठिता परिशीलिता च। अवश्यमेव भवन्तः अभिनन्दनार्हाः सन्ति। इदानीं गतदिवसे एव अयं महान् पर्वताकारः भारः मयि विन्यस्तः अस्माकं वाक्पटुना मित्रमणिना श्रीमता ऋषिराज पाठकेन। अहम् अद्य दर्शं विस्मितः सञ्जातः यत् अस्माकं गुरुवर्याणां यः उपदेशः आसीत् यत् नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी, सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहतु दिशि दिशि, छल छल कल कल प्रवहतु दिशि दिशि, पावन संस्कृत धारा, पावन संस्कृत धारा। इदम् एव कार्यं भवन्तः आचार्याः माधव देशपांडे महोदयाः अस्माकं भारत देशे लब्धजन्मानः पुणे स्थलात् संस्कृतं सर्वमपि समधीत्य देशान्तरं गताः, दिशि दिशि संस्कृतं प्रचारयितुं भवन्तः इदानीम् अमेरिका देशे संस्थिताः सन्ति। अवश्यमेव अयम् उपक्रमः अस्माकं यशस्शेषाणाम् आचार्य वासुदेव द्विवेदी महोदयानां किञ्च तेषां यशस्विनां यशस्कायानां महापुरुषाणाम् अस्ति। यतो हि महाजनो येन गतः सपदः अस्ति नाधिकः अवसरः वक्तव्यस्य, प्रस्तुतमेव आचरामः। यतो हि वाचस्पतिमिश्रेण सांख्यकारिकायाः यत्र या टीका कृता वर्तते तत्र तेन एकं बहु सुन्दरं कथ्यम् उपस्थापितं। सांख्यतत्त्वकौमुद्याम् आदौ एव प्रथमा कारिका व्याख्याता ततः प्राक् प्ररोचना या रचिता तैः, तस्यां ते वदन्ति यत् वक्ता कीदृशः स्यात्। इह प्रतिपित्सितम् अर्थं प्रतिपादयन् प्रतिपादयिता भवति अवधेयवचनः, अप्रतिपित्सितम् अर्थं तु प्रतिपादयन् नायं लौकिकः नापि परीक्षकः इति प्रेक्षावद्भिः उन्मत्तवत् उपेक्ष्येत। इमामेव रीतिम् अनुसृत्य अहं सांख्यस्य विद्यार्थी इदानीं साक्षात् विषयमेव
उपकल्पयामि उपस्थापयामि। मान्याः, अत्यन्तमेव सुन्दरः अयं ग्रन्थः, अभिनन्दनग्रन्थः, यस्य अद्य लोकार्पणम् अन्तर्जालद्वारा क्रियते। अहं तु अद्य ऋषिराज मित्रमणिं रवेमि कथम् अन्तर्जाल आभासिक पटलद्वारा एतत् क्रियते, कथं न गुरुवर्याणां देववाणी परिषदा भौतिक रूपेण अयं कार्यक्रमः समनुष्ठितः। गुरुवर्याः गताः, किं तत् स्थलं तेषां सर्वमपि वैभवम् वयमपि शिष्याः तेषां, तर्हि कथं न तत्र प्रतिवर्षं विशेषरूपेण यद्यपि बहवः कार्यक्रमाः भवन्ति, अयमपि कार्यक्रमः यद्यपि अद्य अन्तर्जालद्वारा समनुष्ठितः, किन्तु भौतिकरूपेणापि तस्मिन् तीर्थे करणीयः एव भाविकाले अस्माभिरिति अस्माकं कश्चन विशेषानुरोधः वर्तते। आदौ मित्रमणिना ऋषिराज पाठकेन बहु सुन्दरम् उपस्थापितं, तदनन्तरं प्रियवरेण अनुष्कल्पेन वत्सदेशराजेन सम्पादकीयं तदंशं च सः मित्रमणिः उपस्थापितवान्, तेन सम्पादकीयांशः उपकल्पितः। तत्रापि बहु सुन्दरः भावः, यतोहि एकः एतादृशः युवा इदानीम् अपेक्षितः वर्तते, यः कार्याणि कुर्यात्। भवन्ति विज्ञाः लब्ध्वा पदं तत्रैव किं फेविकोलवत् भवन्ति सिद्धाः, न इदानीं किमपि करणीयम् इति सिद्धम् आत्मानं ते धन्यं, तत्र आत्मानं धन्यं मन्यमानाः तत्रैव जीवनं यापयन्ति। किन्तु इदानीं ये सन्ति मादृशाः अवादृशाः युवानः सन्ति, प्रेरकाः सन्ति, कार्यकर्तारः सन्ति, तेषामेव योगबलेन इदानीं संस्कृतं जीवति, प्रसरति, दिशि दिशि उपसर्पति इति वयं मन्यामहे। तदर्थं सम्पादकवर्याय अस्मै बन्धवे हार्दिकं धन्यवादं समर्पयामि। अहं पठितवान् अद्य आद्योपान्तं, तत्र सिंहावलोकनन्यायेन सर्वं ग्रन्थं विलोकितवान्। तत्र एकं पद्यं मया प्राप्तं धर्मदत्त चतुर्वेदी गुरुवर्याणां। तस्मिन् पद्ये वत्सदेशराजस्य कृते किमपि काचित् भावना, किमपि भावनम् उपकल्पितम् अस्ति। अयमेव जनः विशेषरूपेण अस्य उपकल्पस्य कृते धन्यवादार्हः अभिनन्दनीयाः पाण्डे महोदयः सन्ति। यथा वा मार्च मासस्य 14 दिनाङ्के 2023 इस्वीवर्षे अन्तर्जालद्वारा अयं सङ्कल्पः कृतः। इयं सङ्कल्पना गुरुभिः कृता। गुरवः तादृशाः एव आसन्। वार्धक्ये अस्माकं मन्ये विशेषः सङ्गमः जातः। अहमपि इदानीं साक्षात् अनुभवामि यत् तेषामेव अन्तेवासी इव सञ्जातोऽस्मि। बहूनि कार्याणि, बहवः कार्यक्रमाः अस्माभिः अन्तर्जालद्वारा समनुष्ठिताः। तत्र तत्र तेषां सद्य उपस्थितिः भवति। कदाचित् वदन्ति स्म, अरे तिवारी जी जरा शर्ट तो पहन लेने दीजिए, या तो दाढ़ी नहीं बनाई और आप वर्चुअल में बुला दिए। एतावान् स्नेहः तेषाम् आसीत् अस्मासु। अनेकानि चलचित्राणि यूट्यूबे स्थापितानि सन्ति तेषाम्। अस्तु, इदानीं तान् यशस्शेषान् अहम् इतः एव प्रणौमि। तर्हि मार्च मासस्य 14 दिनाङ्के 2022 इति वर्षे अयं सङ्कल्पः गृहीतः। पुनश्च तेषाम् 11 दिनाङ्के मई मासे सद्यः एव तत्र परलोकगमनम् अभूत्। वयं सहैव उत्कर्ष महोत्सवे उपस्थिताः, वार्तालापमपि कृतवन्तः, किन्तु दौर्भाग्यम् अस्माकं किमपि सञ्जातं। तेषाम् अयं सङ्कल्पः मनसि एव, किन्तु तेषां प्रियेण शिष्येण धीमता ऋषिराजपाठकेन अयं देववाणी परिषद द्वारा अयं सङ्कल्पः पूरितः वत्सराज सहयोगं समवाप्य। तदर्थम् इदानीं सर्वे जनाः विशेषरूपेण अभिनन्दनीयाः सन्ति। तत्र अहं हिंदी भाषायां लिखितं भावं गुरुवर्याणां पठन् आसम्। तत्र बहु किञ्चित् पठितवान्। गुरुवर्याः किं किं न लिखितवन्तः, ते तु माधव नाम विषये एव बहु किञ्चित् चिन्तितवन्तः। यत् अस्माकं गृहे नामानि यानि भवन्ति तानि देवनामानि भवन्ति।
तत्र नाम स्मरण लाभः अपि भवति। किन्तु ते लिखितवन्तः काचित् स्त्री स्वपुत्र्याः नाम श्लेष्मा इति कृतवती। ते उक्तवन्तः श्लेष्मा इति कथं? ते लिखन्ति यद् इदानीं याः मातरः भवन्ति यदि तासां यदि वार्ता न मन्यते तर्हि जल में वास मकर से वैद इति कर्तुं शक्यते। अतः तासां रक्षितं नाम अपि ग्राह्यं भवति। ते उक्तवन्तः टीटु पिण्टु इति नाम अपि क्रियते तन्न साधु। अस्माकम् आचार्याणां नाम माधवः इति प्रभु नाम वर्तते। नाम संकीर्तन लाभः पुण्यमपि प्राप्यते। अनेनैव प्रकारेण तैः स्वकीया भावना प्रकटीकृता वर्तते। अस्य ग्रन्थस्य रूपरेखा विषये यदि वक्तव्यमस्ति तत्र सारल्येन संक्षेपेण अहं स्वकीयान् भावान् प्रकटीकरोमि यत् किञ्चित् संकलितवान् अस्मि। ततः विशेषरूपेण तु एतत् वक्तव्यमस्ति एव यत् अभिनन्दनं कस्य क्रियते? यः किञ्चित् समाजस्य राष्ट्रस्य कृते कार्यं विशिष्टं कृतवान् स्यात्। अयं महानुभावः तु अस्माकं देशं परित्यज्य संस्कृतिं प्रचारयन् वर्तते विदेशे। अस्य वैशिष्ट्यं तु बहु गुणितम् अधिकम् अस्ति। अतः अयं जनः विशेषरूपेण अभिनन्दनार्हः इति अस्माकं मतं, मम पक्षः अस्ति। अस्य ग्रन्थस्य आदौ सम्पादकीयम् अस्ति। तत्र वत्स देशराज शर्मा स्वकीयं भावं लिखितवान् वर्तते। प्रेरणाशीराशिः यशश्शेषः रमाकान्त गुरुवर्याणामेव वर्तते, यस्य अंशः मया उपस्थापितः एव। देववाणी परिषत् पक्षतः ऋषिराज पाठकस्य भावनापि वर्तते। तदनन्तरम् अयं ग्रन्थः पञ्चाध्यायेषु विभक्तः वर्तते। प्रथमाध्याये माधवमङ्गलम्। अस्य ग्रन्थस्य नाम बहु सुन्दरं रचितम् अस्ति। येन केनापि अस्य अभिनन्दन ग्रन्थस्य अध्याय नामानि प्रकल्पितानि स जनः मया इदानीं भूयसा प्रणम्य। प्रथमाध्याये शुभाशंसनम् आशीर्वचांसि विलसन्ति। तत्र अनेके विद्वांसः किं किं लिखितवन्तः तत्तु अहं विशेषरूपेण किञ्चित् लिखितवान्, किञ्चित् मोबाइल द्वारा फोटो गृहीतवान् अस्मि। एकमेकं पद्यं मनोहरं सर्वम् इति तु विदुषां विचाराः इति सन्ति, किन्तु कवेः भावाः इति चतुर्थाध्याये सन्ति। कवेः रचना विषये ततः अपि मया गृहीताः काव्यांशाः अस्मिन्नेव प्रकरणे श्रावयिष्यन्ते। आदौ अस्माकं श्रद्धेयः डॉक्टर उमाकान्त शुक्ल महोदयः लिखन्ति आचार्य माधव देशपांडे महोदयानां विषये आदौ एव मन्ये। श्रीमन्माधव कवयो विद्वांसः सहृदयाः सुहृद्वर्याः कृष्णोपासन रसिका राजन्तां मानसे विदुषां। द्वितीयं पद्यं तेषां यस्य मनोज्ञा वाणी धिषणा यस्य प्रभामयी रुचिरा विद्वत्सभासु तिष्ठन् भाति स सारस्वतो हंसः। अयं भावः अतीव श्लाघ्यः वर्तते। अस्माकं विशिष्टाः कवयः भवन्ति कृपाराम त्रिपाठी महोदयः। सिद्धाः कवयः सन्ति। ते लिखन्ति मुरली माधवो धीमान् कवीन्द्रः शास्त्र पंडितः। मुरली माधवो धीमान् कवीन्द्रः शास्त्र पंडितः करोति कवितां हृद्यां श्रृंगार गुण भास्वरां। यद्यपि भवतां काव्ये मया अन्योक्तिरपि दृष्टा, मया प्रकृति विषयकमपि किमपि चिन्तनं चन्द्रः कीदृशः सञ्जातः तस्य उद्धरणमपि प्रदास्यामि। बहु सुन्दरं व्याकरण विषये अपि भवद्भिः तत्र छुटकी कृतमस्ति। व्याकरणं कीदृशं शास्त्रस्य पर्या नेत्रिणां विषये अपि भवद्भिः रचितमस्ति इति सर्वं पठनीयमस्ति। अस्तु, दीर्घच्छन्दसु सौन्दर्यम्। अच्छा, भवतां दीर्घच्छन्दसु इति चर्चा यत्र कृता, अहं पठितवान् 10 श्लोकी रामायणं। ततः अपि उद्धरणानि मया गृहीतानि सन्ति। यदि समयः भविष्यति संचालक महोदय पक्षतः तर्हि अहं सर्वमपि उद्धरिष्यामि।
दीर्घच्छन्दसु सौन्दर्यं तस्य सिद्धं स्वभावजं पदलालित्यमाद्यन्तं भाति वृन्दावनोपमम्। अत्र वृन्दावनोपमं माधवम् इति सर्वमपि तमेव माधवं स्मारयत् वर्तते। अस्माकं ललिताः सुकवयः पिन्ना महोदयाः सुरेद्वराः अभिवादनम् इति शीर्षकेण बहु सुन्दरं लिखितवन्तः सन्ति। सर्वमपि पद्यं यदि पठेयं तर्हि भूयान् कालः ययि भूयात्। अथ एकं पद्यं श्रावयित्वा पुरा क्वचित् भारतशास्त्रगन्धो उपजाति पुरा क्वचित् भारतशास्त्रगन्धो पुण्यात्मनां पुण्यपुरी समुत्थः प्रतर्पयन् प्राज्ञमनांसि सम्यक् देशे विदेशे च तथा न पुण्यः तथा महान् माधवगन्धवाहो तथा महान् माधवगन्धवाहो वहन् सुगन्धं वरशास्त्रनिष्ठं बभौ महावारिधिम् अप्यतीत्य संप्रीडयन् शास्त्रविदां मनांसि। दिशि दिशि की जो भावना है अस्माकं गुरुवर्याणां देशान्तरङ्गता वर्तते। अयं भावः अत्यन्तमेव मनोहरः। अनेनैव प्रकारेण राष्ट्रसेवा पराङ्मुखः स्यात् कथम् इति कस्यचित् वर्तते। अच्छा, भवतामेव वर्तते स्यात् कथम् इति। हाँ, तत्तु काले भविष्यति। इदानीम् अस्तु। द्वितीय अध्याये स्मृतिकोशः अस्य ग्रन्थस्य द्वितीयः अध्यायः यः वर्तते तत्र स्मृतिकोशः। मन्ये संस्मरणानि सन्ति बहूनामपि अनुरक्तानाम् आत्मीयानां सुहृदां। तत्र अहं स्मरामि मन्ये उज्जैनस्थानां केदार जोशी महोदयानाम् आदौ संस्मरणमस्ति। भवन्तः कालिदास समारोहस्य चलवैजयन्ती वैजयन्तीं गृह्णन्ति तत्र भाषण प्रतियोगितायाम्। इमां घटनां ते अस्यां स्मृतौ स्मृतवन्तः सन्ति इति अहं स्मरामि। बहु सुन्दरम्। अनेनैव प्रकारेण तृतीयः अध्यायः अभिव्यक्तिकोशः। चतुर्थाध्याये काव्यसमुच्चयः। अयमेव प्राणरूपात्मकः भवतां किमपि कार्यं समाजे दर्शयति। भवद्भिः किं कृतं यथा वा अस्माकं मन्ये ईशोपनिषदि वर्तते अन्ते किं कृतं स्मर इति। कदाचित् स्यात्, इदानीं स्मृतिरपि कदाचित् अपगच्छति। भवन्तः वैदर्भीरीत्यां प्रसाद गुणे अहम् अनुभवामि। सर्वं तु न पठितवान्। यत् मदर्थं सुकरमासीत् तदेव गृहीतवान् अस्मि। यतोहि यस्य दन्ताः कठोराः न भवन्ति ते नारिकेलफलं नैव तत्र भोक्तुम् उत्साहन्ते। इदानीं जम्बूकालः वर्तते, अतः एव अहं जम्बूरसवत् यानि पद्यानि भवदीयानि तानि एव सङ्कलितवान् अस्मि। भवन्तः विदेशं गताः मन्ये इदानीं क्षमन्तां कदाचित् प्रियां संस्मरन्तः लिखन्ति स्यात् कथं दूरं दूरं खलु विधिवशाद् आगतोऽहं विदेशं। मन्दाक्रान्ता छन्दसि वर्तते। अत्यन्तमेव साधु भावना। दूरं दूरं खलु विधिवशाद् आगतोऽहं विदेश। स्वयमेव न गतः, विधिवशात्। कवेः नैपुण्यं प्रतिपदं दर्शयति काव्यमेव। अहं स्वयमेव न गतः। हानि लाभ जीवन मरण जस अपजस विधिः केनापि दिव्येन हृदय स्थितेन यथा नियुक्तोऽस्मि तथा करोमि। तमेव भावं कवि स्वयमेव अत्र प्रकटीकरोति। दूरं दूरं खलु विधिवशाद् आगतोऽहं विदेशं दुःखं तीव्रं स्फुरति हृदये वर्धते चात्युदग्रं सानुक्रोशं प्रणयिनी मयि त्वं विधायानुकंपां लेखं त्वेतं कुरु हृदयगं दृष्टितेयं मदीयम्। लेखं त्वेतं कुरु हृदयगं दृष्टितेयं मदीयम्। कदाचित् मेघद्वारा सन्देशः प्रदीयते, अत्र लेखद्वारा सन्देशः प्रदीयते। अत्रायातः प्रियजनमपि त्वां विहाय स्वभूमौ भवति वियोगं
वियोगः कमपि जनं न मुञ्चति। अत्रायातः प्रियजनमपि त्वां विहाय स्वभूमौ दूरस्थं मे प्रणयि हृदयं तीव्र विस्फोटमेति। हृदय में एकदम ऐसा लग रहा है कि विस्फोट, अपने लोगों को छोड़कर विदेश आ गया, इतना दूर, 7 समुद्र पार। दीर्ये यावत् क्षणमिह पुनश्चिन्तयापि मानो दुःखावेगात् गलित हृदयो दीन दीनत्वमार्तः। मन्ये इदं पद्यं महाकविः कालिदासस्य मेघदूतस्य संस्मारकमेव वर्तते। भवन्तः अत एव अभिनन्दनार्हः इति वर्यः प्रथमः पक्षः। द्वितीयः, देशान्तरं संस्कृतिः नीता भवद्भिः, अतः पुनश्च इदानीम् अयं भावः प्रकटीकृतः। अत्रापि चतुर्थे अध्याये मन्ये 33 काव्यशीर्षक द्वारा कविताः प्रस्तुताः सन्ति इति स्मरामि। अन्ये कवयः कपयः, अन्ये कवयः कपयः कविरेकः कालिदास इत्युक्ते कातिशयोक्तिः कथयतु रसिको मे शारदा भक्तः। ऐकान्तवृथायासं कुरुषे कविताक्षरैः। एतत् पद्यं सद्यः तत्र वर्तते तेषां मन्ये यद्घूर्णयति तच्छिरं छिरः, तद्वद् वर्तते तत्। ऐकान्तवृथायासं कुरुषे कविताक्षरैः अनुक्तामपि ते प्रीतिं हृदयेन शृणोम्यहम्। महाकविः कालिदासस्य सैव भावः अकथितोऽपि ज्ञायते। बहुत सुंदरम। संचालक महोदय द्वारा अहम मध्ये एव सूचनीयः, यतोहि कदा समापनीयः वक्तव्यांशः मया इति। व्याकरण विनोद शीर्षक द्वारा भवन्तः लिखितवन्तः नारिकेल इवेदं मे भाति संस्कृत वाङ्मयम्। कवेः मनोविनोदः दर्शनीयः वर्तते। नारिकेल इवेदं मे भाति संस्कृत वाङ्मयम् आदौ व्याकरणं भिद्ति रसं ततः उपायं सर्वविद्यानां संतो व्याकरणं विदुः उपेयं येत मन्यन्ते तान् असाध्यान् बभाषिरे। अनेनैव प्रकारेण काशी विषयेपि भवद्भिः किञ्चित् लिखिता भावना काचित्, तां भावनामहं पंडितानां विषये कदाचित् भवितुम् अन्योक्ति विषये इति। वीथ्यां वीथ्यां यदा काश्यां जनाः पंडितमानिनः, वीथ्यां यदा काश्यां जनाः पंडितमानिनः मादृशा न विजानन्ति निर्णये त्वं कोत्र पंडितः। मादृशाः न विजानन्ति निर्णये त्वं कोत्र पंडितः। अपंडिताः पंडिताश्च वादयन्ति स्वडिण्डिमान् यथा काश्यां तथा सर्वे मदीये पुण्यपत्तने। अनेन पद्येन काचित् भावना व्यक्ति भवति, यतोहि ये परंपरावादिनः भवन्ति ते नवीनतां नैव स्वीकर्तुम् उत्सहन्ते। अयमेव पक्षः कवेः इदानीं पद्येऽस्मिन् स्यूतः इति मम काचित् भावना अस्ति। अन्ते रामायण 10 श्लोके तु चेतः प्रसादयति। अत्यन्तमेव सुन्दरम् एतत् वर्तते। एतदर्थं भवन्तः विशेषरूपेण अभिनन्दनार्हाः। अस्माकं मित्रैः अभिनन्दन ग्रंथ द्वारा भवतां समज्यां कुर्वन्तः सन्ति, तत्तु अत्यन्तमेव साधु। यतोहि अनेन यत् क्रियते अस्माकं समाजस्य ये कर्तारः सन्ति तेपि कदाचित् ध्यास्यन्ति यत् निर्व्याजं संस्कृते सेवा यदि क्रियते तर्हि जनाः स्मरन्ति। कृतज्ञाः सन्ति लोके, कृतज्ञाः न सन्ति। कृतज्ञानां तु पृथ्वी एव, किन्तु कृतज्ञाः अपि सन्ति। यथा सत्येन तपते रवि सत्येन वाति वायुश्च सत्यं सर्वं प्रतिष्ठितं। तर्हि भवन्तः लिखितवन्तः रामो योध्यापतिर्मे वसतु हृदि सदा दीर्घच्छन्द प्रयोगः। रामो योध्यापतिर्मे वसतु हृदि सदा धर्मदीपो जगत्यां नित्यं चर्यां तदीयां स्मरतु मम मनो विस्मयं वर्धयन्तीं त्रेतायां जातजन्मा रघुपतिरगमद् दक्षिणस्यां दिशायां
त्रेतायां जात जन्मा रघुपतिरगमद् दक्षिणस्यां दिशायां लंकाधीशं निहन्तुं जनक नृपसुतां मोक्तुमुद्दण्ड धन्वा। उद्दण्ड धन्वा एकमेकं विशेषणम् अन्वेष्टव्यम्। कवेः प्रतिभा तत्रैव प्रस्फुटिता भवति यत्र स्वकीयं विशेषणं भवति, पदं स्वकीयं भवति, तदेव प्रतिभाति यत् अस्मिन् कवित्वं स्फुरति। षष्ठं पद्यं पठामि। इदानीं मेघुत् तत्र दर्दुरोत्प्लुतिन्यायेन गच्छामि। श्रुत्वा क्रोशं भगिन्या शूर्पणखायाः नासिकाच्छेदनं जातं। षष्ठे पद्ये श्रुत्वा क्रोशं भगिन्या अतिशयकुपितो रावणो दानवोऽसौ। श्रुत्वा क्रोशं भगिन्या अतिशयकुपितो रावणो दानवोऽसौ आयातो यत्र रामो वसति घनवने दण्डके रामचन्द्रः कृत्वा दूरं कुटीरात् दशरथतनयं मायया राक्षसोऽसौ सीतामेकाकिनीं ताम् अहरदपि च तां स्वां पुरीं प्रत्यनैषीत्। अन्तिमं सेतुं बद्धार्णवेशौ चपल तरगतिः सेतुं बद्ध्वार्णवेशौ चपल तरगतिः प्राप्य लंकापुरीं तां सभ्राता वानरैश्च प्रमथित सकला मित्रसैन्यः स रामः लंकाधीशं निहत्य प्रियजनकसुतां मोचयामास वीरः। कामादायातिवेगात् पुनरगमदसौ राघवः स्वामयोध्याम् इति रामायणम्। पश्चात् रावण कुंभकर्ण हननम् एतद्धि रामायणम्। अस्तु माधवः रामायणं रचयति, रामः माधवीं वृत्तिं रचयति। इयमेव भावना अस्माकं सर्वदैव स्फुरिता स्यात् इति अहम् अनुमिनोमि। पंचमे माधव काव्य समीक्षणं वर्तते, तस्य विषये तु अस्माकम् आचार्याः अग्रे वदिष्यन्ति एव। अहम् अनुभवामि अस्माकं सर्वेपि यथा वा गुरुवर्याणां परिवारपक्षतः आनन्दवर्धन भ्रातरः इदानीं तत्र दृष्टिपथम् आयाताः, अन्ये भवन्तः सर्वेपि अभिनन्दनार्हाः एव सन्ति। वक्तव्यं तु बहु अधिकमस्ति, किन्तु अत्रैव तत्र विरमामि। यतोहि परिषदि यत्र विद्वांसः स्युः अस्माकं श्रद्धेयाः स्युः, विशेषरूपेण अस्माकं श्रद्धेयाः पाठक महोदयाः कुलपतिवर्याः इदानीं दृष्टिपथम् आयाताः। सादरं तान् प्रणमन् भवतः सर्वान् अपि प्रणमन् अहं विरमामि। अमरवाणी विजयतां विजयताम् अमरवाणी। नमो नमः। वयं सर्वेपि भृशम् अनुगृहीताः। वस्तुतः वयं सर्वेपि पुण्यशालिनः स्मः। संस्कृतविद्यायां प्रवेशः भाग्यात् भवति, पुण्यात् भवति। अतः अग्रे विद्वद्भाषणाय कल्लिचैडुरुचि विश्वनाथकृष्णन् गुरुवर्यं प्रार्थयामि। सर्वेभ्यो नमो नमः। समुपस्थिताः विद्वञ्जनाः सादरम् अभिवादये। ओम श्रीमातुश्चरणौ नत्वा पितुः पादौ प्रणम्य च संप्रणम्य कुरून् विप्रान् धेनुप्रियं भजे। श्रीमत्काञ्चन पर्वतप्रविलसन् मन्दाकिनी मङ्गलस्नानप्राप्त गिरीन्द्रजास्तनगलस्तन्यं पिबन्तं मातुर्गण्डसुदर्पणे हरमुख श्रीवस्व सम्मार्जने वीक्षन्तं निजमानं गणपतिं वन्दे किशोराकृतिम्।
धातुश्चतुर्मुखी कंठ शृंगाटक विहारिणीं नित्यं प्रगल्भवाचालाम् उपदिष्टे सरस्वती। आषाढ़ नवरात्रि महोत्सवावसरे भारती कटाक्ष परिपूर्ण विभवानां सुरभारती सेवकानां वाक्विलास संपन्नानां सहृदय हृदयाह्लादकानां सुश्रुतानाम् आचार्य डॉक्टर माधव देशपांडे महाभागानाम् अभिनंदन ग्रंथस्य लोकार्पण महोत्सवं संवीक्ष्य अमन्दानंद संदोहम् अनुभवामि। महाकवि हर्षः नैषध महाकाव्ये विद्यासंपन्न विदुषां लक्षणं कथयति। अधीति बोधाचरण प्रचारणैः दशाश्चतस्र प्रणयन्नुपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयं न वेत्मि विद्यासु चतुर्दशस्वयं। यो विद्यानुरागी उर्मुखोच्चारणानुच्चारणपूर्वकम् अधीत्य तद्विद्यान्तर्गत भाव सूक्ष्मादिना सम्यक् अवबुद्ध्य आचरणे सन्निवेश्य तत्पश्चात् यथाक्रमं संप्रसार्य विद्यां संरक्षति स एव विद्यावान् भवति। डॉक्टर माधव देशपांडे महाभागः विद्यावान् न कोऽपि सन्देहः। यदि वयं कवेः काव्योद्याने परिभ्रमामः तर्हि विविध प्रफुल्लित पुष्पगन्धीनि पद्यानि समाघ्राय काव्यरसमास्वाद्य आनंद सुधा सागरे निमङ्क्ष्यामः। देवभाषायां 2,000 पद्येषु विरचिता वृन्दावनीय श्रीकृष्ण लीला सहृद हृदयेषु नरी नृत्यते। हिंदी भाषा कविकुल सरोज हरिवंशराय बच्चनस्य देववाण्यां भावानुवादः काव्यरसिकान् मादयति। मराठी वाणी कविकुलभूषण कुसुमाग्रजस्य पृथिव्याः प्रेमगीतानुवादः मनोहारी। आंग्लवाक्तल्लजः रॉबर्ट फ्रास्टाभिधेय प्रख्यात कवेः निद्रापूर्वं गन्तव्यं सहस्रं योजनानाम् इति पद्यानुवादः जनमानसं रोचयति। काव्योद्यान सुरम्य वीथि वलये माध्वी सुगंधावृता सानंदं कवि माधवेन रचिता वृंदावनीयं कथा। हिंदी स्वांग्ल मराठी काव्य सुबदान्याहृत्य सत्संस्कृते भावानूदित पद्यगान विभवैः संशोभते माधवः। आचार्य माधव देशपांडे महाभागानां वाक्चातुरी लेखनकला काव्य कल्पनादेः विवर्धनाय आचन्द्रार्कं यशःकाय संप्राप्तये वेदोक्तायुरादि समस्त मंगल संपत्सिद्धये सर्वेश्वरं प्रार्थयामि। सर्वेश्वरं प्रार्थयामि। श्रीराम। गुरुवर्याणां धन्यवादः वादाः। इदानीं माधव महिमा मृतोदय हेतवे डॉक्टर राधा। सर्वेभ्यः सर्वाभ्यश्च नमो नमः। एवञ्च गुरुवर्य माधवदेशपाण्डे गुरूणां चरणकमलयोः मम श्रद्धा पुष्पाञ्जलिः अर्प्यते। प्रथमवारं गुरूणाम् अयमेव ग्रन्थः मया बहुकालपूर्वं पठितः, द मीनिङ्ग् आफ् नौन्स्। यत् शास्त्रीयरूपग्रन्थः विद्यते, बहुकालानन्तरं गुरूणां काव्यसौन्दर्यम् अपि किञ्चित् ज्ञातं कृष्णविषयकश्लोकपठनेन। अद्यावधि च एतद् अमृतरूपं काव्यामृतं प्रतिदिनम् एव आस्वाद्यते। तदर्थं तेषां चरणकमलयोः श्रद्धापुष्पाञ्जलिव्यक्त्यर्थं एकः श्लोकः मया रचितः, यत्र तेषां मीनिङ्ग् आफ् नौन्स् इति ग्रन्थस्य विषये किमपि सूचितमपि स्यात्, एवञ्च एतेषां काव्यरचनायाः विषये अपि श्लेषेण
स्तुतिः स्याद् इति एव मम भावना। अतः इदानीमेव इमं श्लोकं श्रावयामि। यन्नामामृतमर्थमन्तशतपङ्क्त्योत्सिक्ति कीर्ति ईश स्यादसुधां श्लोकरसं सोऽयं त्वया स्तूयते गद्ये पद्यसरित्सु माधव गुरो त्वां नौमि कञ्जोपमम्। नमो नमः। अत्यन्तमेव रमणीयं पद्यं भवती श्रावितवती। इदानीम् अहं दण्डपाणिराचार्यां निवेदयामि यत् ते सुधीमाधवप्रशस्तिपाठम् आचरतु इति। ॐ ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नमस्कारेभ्यः अत्र उपस्थितेभ्यः विद्वद्वृन्देभ्यः। अहं प्रत्यक्षतः अधुना आगन्तुं न पारयामि, ततः मार्गे यात्रायामस्मि। तथापि गुरुवराणां विषये किमपि उल्लिखितं विद्यते मया, यच्च तेषां काव्यपाठेन तेषां मनस्तोषम् अतीव तत्र दर्शं मया यल्लिखितं मम या भावकुसुमाञ्जलिः विद्यते तद् एव विषयं मया अधुना भवतां पुरस्तात् स्थाप्यते। तत्र अहं क्षाम्यः यत् मम अधुना कण्ठश्लेषोऽपि तत्र मुग्धा विद्यते। तच्च यथा ध्वनि श्रूयते वा? आं श्रूयते। ध्वनि श्रूयते सम्यक्। तर्हि तेषां विषये अहं तत्र सुधीमाधवप्रशस्तिं लिखितवान् अस्मि। तमेव आधारीकृत्य भवतां सर्वेषां पुरतः वच्मि। संस्कृतायार्पितप्राणः यस्य प्राणोऽपि एवं च प्रणश्च संस्कृताय अर्पितः तथा श्रीमाधवो देशपाण्डे विद्वान् विजयते तराम् सरसैः शैशसत्काव्यैः श्रुतिपीयूषवर्षिभिः काव्यालङ्काररमणः नरान् रमयते तराम् माधवाङ्घ्रिजलजद्वयश्रितः माधवः भगवान् श्रीकृष्णः माधवाङ्घ्रिजलजद्वयश्रितः माधवी महितधीधनोज्ज्वलः माधवी लक्ष्मी माता माधवीय शुभमञ्जुमानसः माधवीय सुम इत्युक्तौ माधव वसन्तः तेषां काव्यानि माधव सुमानीव भवन्ति इति मम आशयः। माधवीय सुमञ्जुमानसः माधवो बुधवरो जयेत्तरा शास्त्रास्तविषु अप्रतिमप्रभाभिः उदञ्च दुष्कृष्टशौर्यशाली अटाट्यमानो महितात्ममानः पंचाननः सैष कविश्चकास्ति काव्यांग सर्वरस मनस्क भृंगम अर्थात ये काव्यम आस्वादितुम् इच्छन्ति तेषां सर्वेषां मनस्वरूपं कमलं विद्यते तस्य भृङ्गस्वरूपाः एते शब्दोच्चयोचित चकाचित भावरंगम काव्यानुषंगी जनमान समीप संगम श्रीमाधवम कविधुरंधरमेन मीरे।
पुनः विविध भाव विभावन शालिनी सहृदया हृदयांबर वाहिनी सुकविता कविता पनिवारिणी जयतु माधव मानस शायिनी। तत्र इदं च पद्यं यमकालङ्कारेण इदं विद्यते। तत्र सहृदया हृदयांबर वाहिनी इत्यत्रापि पुनः काव्योदध्योच्छलदलगुसत्फुल्लकल्लोलमाला लीलालुल्सत्सुरगुरुकलो दीप्यमानार्कमालः भावोद्गारग्रहणधिषणानीतशास्त्रार्थसिद्धिः शौण्डः पण्यः कविमणिगणो पण्डितो देशपाण्डे। एवं च अत्र प्रधानं वैदिकाख्यगणे राज्ये वत्सराजेन राजिते राज्यमाना पदे तत्र श्लोकशल्यचिकित्सकाः नन्दयेदन्तरात्मानं विन्दयेदमृतासनं मन्दयेन्न सतां धैर्यं माधवीयाभिनन्दनं नन्दयेदन्तरात्मानं विन्दयेदमृतासनं मन्दयेन्न सतां धैर्यं माधवीयाभिनन्दनम्। पुनः अन्तिमे उपसंहारश्च अभिनन्दन भावेन याथार्च्य विषयान्विता विनतः सत्य मनसा प्रस्तुतिः प्रस्तुता मया विनतः सत्य मनसा प्रस्तुतिः प्रस्तुता मया। नमः सर्वेभ्यः इत्युक्त्वा अहं तेषां चरणयोः हार्दं तत्र नमस्कृतिं विज्ञाप्य समानिं विरमामि। धन्यवादाः। मनोहराणि पद्यानि भवद्भिः विरचितानि, अतः साधुवादः भवद्भ्यः प्रदीयते। इदानीं डॉक्टर माडिक ठकार महोदयायै प्रार्थ्यन्ते यत् ते स्वकीयान् विचारान् प्रकटयन्तु इति। नमो नमः। अहं हिंदी भाषया किंचित वक्तुकामस्मि। एवमेव। माधव देशपांडे जी वो मेरे बड़े भाई है, तो पहले मैं उनका अभिनंदन करती हूँ और देववाणी परिषद और वत्स देशराज शर्मा जी के लिए आभार प्रकट करती हूँ इस अभिनंदन ग्रंथ के लिए। वो माधव मेरा बड़ा भाई है। वो जब से छोटा था बहुत ही शरारती लड़का था और हम बहुत लड़ते झगड़ते थे, लेकिन बाद में वो जब बड़ा हुआ वो तिलक महाराष्ट्र विद्यापीठ में हर रोज सोने के लिए जाने लगा, तो मार खाने से मेरी छुट्टी हो गई। और वो जबकि वो उधर जाता था तो हमारे गुरु थे भागवत, उनकी फोटो है उस ग्रंथ में, तो वो बोलते थे कि बच्चों को पहले सोना चाहिए, फिर प्रातः जल्दी उठ करके अध्ययन करना चाहिए। तो वो उसको फोन करते थे कि चलो माधव मैं तुम्हारे लिए चाय बनाता हूँ। तो माधव बोलता था कि नहीं नहीं गुरुजी मैं सोया ही नहीं हूँ। तो वो बोलते थे कि अभी तू सो जा, फिर थोड़ी देर बाद चाय बनाते हैं। और जो भी हमारे कई गुरुजन ऐसे थे जो बहुत ही स्ट्रिक्ट थे उस दिन, तो उनके घर में भी माधव को हमेशा चाय और खाना मिलता था, क्योंकि वो अध्ययन में बहुत अच्छी तरह से अध्ययन करता था। तो 12 साल तक वो तिलक महाराष्ट्र विद्यापीठ में सोने के लिए जा रहा था। और हमारे घर में मेरे पिताजी के कई दोस्त थे, जिसमें जोशी सर भी थे, जिनकी भी छायाचित्र इस ग्रंथ में है। तो जब भी माधव छोटा था उन्होंने बोला कि अगर ये लड़का अच्छी तरह से अध्ययन करेगा तो मैं उसको विदेश भेजने के लिए तैयार हूँ। तो वो बहुत साल पहले वो विदेश गया, और जब से वो विदेश गया है हम अकेलापन महसूस करते हैं। और जब वो विदेश गया तो सब लोग मेरी माता जी को बोलने लगे कि तुम्हारा बेटा मन्नत मांगने से नहीं हुआ है पैदा, ऐसे ही भगवान का दिया हुआ है, तो इसलिए तुम उसको जाने दे रही हो। लेकिन मेरी माँ ने और पिताजी ने उसको उधर जाने के लिए अनुज्ञा दे दी। तो उधर जाके जो भी उसके गुरुजनों ने उसको पढ़ाया और उसके परिवारजनों ने उसको सहभाग किया,
उस सब का सार्थक उसने किया है और देववाणी परिषद ने उसका अभिनंदन करके अभी बहुत बड़ा काम किया है। धन्यवाद। क्योंकि उस दिन तो लड़कों को अमेरिका में भेज देना भी बहुत मतलब ये था, और माधव अकेला बेटा था, इसलिए वो सब परिवारजन मेरी माता जी को बोलने लगे कि तुम कैसे उसको भेज रही हो, तुमको तो नहीं भेजना चाहिए, अकेला बेटा है करके वो उधर चला जाएगा तो तुम्हारी तरफ कौन देखेगा। लेकिन वो उसने मेरे पिताजी ने और माताजी ने बड़प्पन दिखा के, और भी कई गुरुजन हमारे घर में आते थे और वो बोलते थे कि नहीं नहीं उसको अध्ययन करने के लिए उधर भेज दो। तो सब लोगों का उसकी विद्वत्ता तो है ही, लेकिन सब गुरुजनों का और परिवारजनों का भी बड़प्पन उसके साथ भी है, और हमारे सब लोगों की शुभेच्छाएं उसके साथ है। धन्यवाद। प्राचीनकाले कालिदासः आसीत्, इदानीं कालिदाससदृशः कविः भवति न वा इति कदाचित् अनन्तरं कथयिष्यति। परं माधव मुरलीधर देशपाण्डे सदृशाः कवयः इदानीमपि वर्तन्ते, येषां श्रवणम् अस्माकं मोदाय एव भवति, येषां संरक्षणम् अस्माभिः कर्तव्यम्। इदानीं ये मुख्यातिथयः सन्ति ते अस्माकं कुलगुरुचरणाः प्रोफेसर मुरली मनोहर पाठकवर्याः सन्ति। अथ च मुख्यातिथि वक्तव्येन सह तत्र ग्रन्थस्य लोकार्पणमपि तत्र विधातुं प्रार्थ्यन्ते सर्वेपि। धन्यवादः। मम वाणी श्रूयते वा भवद्भिः? श्रूयते गुरव। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। वंशीविभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने, कृष्णात् परं किमपि तत्त्वमहं न जाने। अद्य श्री माधव मुरलीधर देशपांडे महाभागानां संस्कृत विदुषां संस्कृत कवीनां सम्मानने तस्य अभिनंदन ग्रंथ रूपेण लिखितस्य ग्रंथरत्नस्य माधव महिमा इत्याख्यस्य लोकार्पणावसरे सदसः अस्याः सादस्पत्यं निभालयन्तः तत्र भवन्तः श्रीमन्तः आचार्याः विष्णुकान्त शुक्ल महाभागाः अत्र विशिष्टातिथिरूपेण समुपस्थिताः उमाकान्त शुक्ल महाभागाः, यस्याः वाणी अस्माभिः श्रुता अमेरिकातः सम्प्राप्ता डॉक्टर राधा महोदया, एवमेव देशपांडे महाभागानां या अवरजा डॉक्टर माणिक ठकार महाभागा, तस्यापि वाणी अस्माभिः श्रुता। योगेश्वर महाभागाः एवमेव दंडपाणि आचार्य महाभागाः नैकेषां विदुषां वचनमश्रावि अस्माभिः श्री अरविंद कुमार तिवारी महाभागेन अस्मत् प्रेष्ठेन यत्किमपि उक्तं तत्सर्वं मन्ये समीक्षात्मकं वा विस्तृताख्यानरूपं वा आसीदिति सर्वे विदन्तेव। अत्र अयं कार्यक्रमः अत्यन्तं सम्यक्तया जातः। इदानीम् अहं
गतदिवसतः एव वायरल इत्यनेन ग्रस्तोऽस्मि। अत्यन्तं ज्वर आसीत्। इदानीम् औषधिं गृहीत्वा भवतां सम्मुखम् अहम् उपस्थितोऽस्मि। एते महापुरुषाः कीदृशाः इति सर्वे ज्ञातुं शक्नुवन्ति। एतेषां प्रभावेण, एतेषां रचनया, एतेषां विश्वस्मिन् विश्वे यत् यशः प्रवर्तितं वर्तते, स्थितं वर्तते, व्याप्तं वर्तते, तत्सर्वं दर्शं वस्तुतः वयम् अत्यन्तम् आनन्दं गच्छामः। अत्यन्तं हृदये अस्माकं समेषामेव हृत्सु महान् कश्चन तादृशः आनन्दः समजायते। एतेषां महाभागानां मम परिचयः 1920 ख्रीष्टाब्दे जातः। तत्र केवलं दूरभाषद्वारेण काचिन चर्चा आसीत्। तदानीम् अहं गोरक्षपुरे आचार्याध्यक्षरूपेण कार्यं कुर्वन् आसम्। एकवारमेव निवेदनात् परं सः स्वकीयां स्वीकृतिं दत्तवान् इति मे मनसि महान् मोदः तत्काले समजनि। यतोहि एतादृशाः विद्वांसः अत्यन्तं सरला एव भवन्ति, सरसाः भवन्ति, हृद्याः भवन्ति, मोददायकाः भवन्ति, आनन्ददायकाः भवन्ति। तेषां वदनं प्रसाद, इदानीम् एते पदं समायान्ति मम वदनं प्रसाद सदनं सदयं हृदयं सुधा मुचो वाचः करणं परोपकरणं येषां नते वन्द्या। एतादृशाः महापुरुषाः सर्वेषामेव वन्द्या भवन्ति। एतेषां मया ज्ञातं ग्रन्थेनानेन एतेषां गोत्रं भारद्वाज गोत्रं वर्तते, ममापि गोत्रं भारद्वाज वर्तते इति आवयोः इदानीं साम्यं जातं। न केवलं गोत्रदिशैव अपि तु नामदृशापि तत्र वर्तते। एतेषां नामास्ति माधव मुरलीधर देशपाण्डे, अहं मुरली मनोहरः। एते माधवाः मायाः लक्ष्म्याः धवाः, तथापि सन्तः एते मुरल्याः धराः, अहं मुरल्या मनोहरः। यां मुरलिकाम् एते धारयन्ति तया मुरल्या एव अहं मनोहरो भवामीति अस्माकं नाम साम्यादपि अस्माकं कश्चन सम्बन्धो वर्तत इति सर्वे विदन्तु। एतेषां महाभागानां विषये बहु उक्तं वर्तते। प्रथमं मया इदमेव ज्ञातमासीत् यत् एते महान्तो वैयाकरणाः भाषाशास्त्रधुरीणाश्च, किन्तु ग्रन्थस्यास्य अवेक्षणेन मया ज्ञातं यद् एते अत्यन्तं सुकवयः सन्ति। काव्यस्य चरमां सीमां एते स्पृशन्ति इति एतेषां वाक्यविन्यासैः, एतेषां छन्दोविन्यासैः, एतेषां गीतविन्यासैः एतादृशी माधुरी अस्माभिः सर्वदैव आस्वाद्यते। एतस्य काव्यस्य नैके पक्षाः अरविन्दकुमारेण प्रख्यापिताः। तत्र अहं किञ्चिदपि न वच्मि, किन्तु एतस्य एकं तादृशं वैशिष्ट्यं मनसि आयातं यत् अत्र प्रकटीकर्तुं शक्यते, अत्र प्रस्तोतुं शक्यते। तद् वैशिष्ट्यं तु एतेषां 130 संख्याकाः रचनाः अत्र संगृहीताः ग्रन्थेऽस्मिन् ग्रन्थेऽस्मिन् वर्तन्ते। तत्र 18तमी रचना या अस्ति हिरण्यपारिणी विदधे रातु शर्मा। मंत्रात्मकोऽयं संग्रहः। अत्र 4 मन्त्राः सन्ति। सर्वे भवन्तः जानन्ति यत् भारतीय काव्य परंपरायां कालिदासादारभ्य तन्य परंपरायां केवलं कालिदासस्य एको मंत्रः एका ऋक् दृश्यते अभिज्ञान शाकुन्तले अमीं वेदीं पुरतः कृतदर्शना इति। किन्तु अत्र तादृशा एव 4 मन्त्राः अस्माकं दृष्टपदं समानीताः। तत्रत्या यापि भाषा वर्तते, यदपि वैशिष्ट्यं वरीवर्ति, तद् वैशिष्ट्यं तु मंत्रदृष्टीनां ऋषीणामेव वर्तते इति किंचन महदाश्चर्यं, कश्चन महतः आश्चर्यस्य विषयोऽयं वर्तते। भगवतः एतादृशी कृपा
एतस्मिन् वर्तते। अहं तत्रत्यान् कांश्चन मन्त्रान् श्रावितुमीहे। तत्र त्रिष्टुप् छन्दसः भाषापि वैदिकी एव अस्ति। इदानीन्तन्या भाषा तत्र नास्ति। एते महानुभागाः स्वकीयं हार्दं प्रकटयन्ति। उपोवान् नाधमानो बृहद्वसु यामिश्रवो यच्छतं सुप्रकेता अवसेन्द्रा वरुणा। अवसेन्द्र इन्द्रावरुण इत्यस्य प्रयोगः यदेव क्रियते। अवसेन्द्रा वरुणा प्रमावतं क्रतुं नो धत्तं सुक्रतु पार्ये दिव्। एतादृशः विलक्षणो मन्त्रः। एवमेव ओजस्वन्तं नः प्रकेतं धियन्धा धत्तं शर्म मानो अचित्ति। अचित्ति इत्यस्य प्रयोगः अद्य दीर्घं छन्दसं दैर्घ्यं वर्तते। अद्य सन्तु सुमनसो जनाः सह संगे पश्यन्ति कवयो धियं नः। एवमेव उद्देवीर्यन्तु चिकितुषो मनीषा चिकित्वांसं। चिकित्वांसं प्रत्ययस्य एतादृशः प्रयोगः अत्र वर्तते। चिकित्वांसं सुकविमानशन्तु सनो अद्य महते सौभगाय हिरण्यपाणिर्विदथे रातु शर्मा। एतादृशानां मन्त्राणां पाठनेन वयं सकृदेव अवगच्छामः यत् विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजांसि। एतादृशाः ये मन्त्राः तत्र ऋग्वेदे सन्ति ते सर्वे मन्त्राः एतेन महाभागेन स्मृतिपथं नीताः। एतत् कृतेपि एते धन्यवादार्हाः, एते प्रतिष्ठार्हाः सन्ति। एतादृशी वाणी कस्यचनापि कवेः इदानीन्तनीयस्य नास्तीति निश्चं प्रचं वक्तुम् अहं प्रभवामि। मान्याः, ग्रन्थस्यास्य आनयने वत्सस्य देशराजश्रवणः कीदृशं योगदानं कीदृशम् अनुष्ठानम् इति अवगन्तुं शक्यते। सः वस्तुतः न केवलम् एकः सुधी कविरेव अपि तु समीक्षकः महान् कश्चन विद्वान् वर्तते संस्कृत भाषायाः देववाण्याः। सः एतत् कृते अस्माकं समेषामेव आशीर्वादार्हः धन्यवादार्हः च। मान्याः, एतेषां महापुरुषाणां यः कोऽपि व्यक्तिपक्षः यत्किमपि काव्यं वा अस्माकं पुरतः स्थापितं तत्र मन्ये एतस्याः धर्मपत्न्याः शुभांगी देशपांडे महाभागायाः योगदानं कदापि विस्मर्तुं न शक्यते। यतोहि विना तस्य सहयोगम् एते किमपि कर्तुं न शक्नुवन्ति इति अहं दृढं मन्ये। अन्ते वक्तुं वर्तते एते तदेव श्रावित्वा विरमिष्यामि। माधव देश वर्य महते स्यान्मे प्रणामानि। केवलं प्रणामाञ्जलिमेव निवेदयितुम् अहं कल्पयामि। नम्रो हृद्यवचो विभूषितमुखो मन्दस्मितेनाञ्चितः सौम्य साधुमणिर्विशुद्ध हृदयः सौशील्यभूषान्वितः शास्त्रज्ञः शुभ काव्य निर्मिति परः शब्दाम्बुधेः पारगः श्रीमन् माधव देश वर्य विबुधः सम्मान्यते भीक्षुणशः सज्ञान भाषा निखिलं हि विद्वत् वृन्दं चकोरं हि धिनोति योऽसौ सत्काव्य वर्षी बुध माधवार्यो जेजेतु कीर्त्या लसितः सदैव व्यासीय वेदांत नये प्रवीणः सच्छस्त्र शास्त्राम्बुधिपारगश्च अहर्दिवं शास्त्र विचार लग्नः श्री माधवार्यो जयता जगत्याम्। नाना भाव निबंधनो रसगुणालंकार रीत्युज्ज्वलः हृद्यैः शब्द निगुम्फनैश्च महितः विद्वत् समाराधितः श्रीमन् माधव देश वर्य सुजशः
प्रख्यापकः साधुभिः लेखैश्चापि युतोऽभिनन्दन परग्रन्थः सतां स्यान्मुदे। अन्ते विद्वद्धुरेण शुभमाधव देश पांडे वर्याभिनंदन परं हि किमप्यपूर्वं सद्भाव मंजुल पदावलिराजपूर्णं ग्रंथं विभाव्य नितरां मुदितोऽस्मि भूया। एतावत् गिरिवचोभिः स्वकीयां वाचं अवसाययामि। अन्ते च भगवन्तं श्री माधवं प्रार्थये। एकेन श्लोकेन शास्त्र सेवां सदा कुर्वन् काव्य सेवां तथैव च सत्शिष्यान् प्रेरयश्चापि जीयाच श्रीमाधवः सदा इति शं सर्वेभ्योऽपि नमो नमः। पुनः पुनः प्रणामाञ्जलिं निवेदन् विरमामि इति शम्। भवतां तत्र अत्र आगमनेन एव वयं परिपूताः, अतः भवतां विशेषं हार्दं तत्र हार्दिकं तत्र अभिनन्दनं करोमि। तदनु ये अस्य सत्रस्य विशिष्टातिथयः भवन्ति ते सन्ति पंडित विष्णुकान्त शुक्ल महाभागाः। ते प्रार्थ्यन्ते यत् स्वकीयैः आशीर्वचोभिः अस्मान् आप्लावयन्तु। मन्ये गुरूणां म्यूट् अस्ति। अनम्यूट कुर्वन्तु गुरवः।
ठीक है। ये अस्माकं मध्ये विराजमानाः सन्ति पंडित विष्णुकान्त शुक्ल महाभागाः ते ज्ञानवृद्धाः अपि सन्ति वयोवृद्धाः अपि सन्ति अस्माकं सर्वेषाम् अपेक्षया तान् अनुरुन्धे यत् ते अध्यक्षीयम् उद्बोधनेन अस्मान् सनाथीकुर्वन्ति इति। भवे मनो भवेन बलिजित् कायः पुरा स्त्रीकृतो यश्चोद्वृत्त भुजंग हारवलयो गंगां च योधायत् स्याहु शशिमच्छिरोहर इति स्तुत्यञ्च नामामराः पायात् स स्वयमन्धकक्षयकर त्वां सर्वदो माधव, त्वां सर्वदो माधव। आज के इस अद्भुत कार्यक्रम के लिए सबसे पहले मैं आज के जो मुख्य अतिथि महोदय हैं, जो अपने रुग्णावस्था में भी यहाँ पधारे, हमारा सबका उत्साहवर्धन किया, धन्यवाद करता हूँ। आज के जिनका सफरिया कार्यक्रम चला, महाजी देशपांडे, उनके लिए हम सबकी ओर से हम उनको बधाई देते हैं। उनका रचना बराबर चलती रहे, को आयुष्मान रहे, स्वास्थ्य रहे, सपरिवार वृद्धि वृद्धि प्रज्ञा सुख श्रियाम धर्म संतानो वृद्धि सप्तते संतु। आज के इस कार्य के जो संस्कृत की सेवा की है और मेरे कहने के बाद जिन्होंने बड़ी तेजी से इस अभिनंदन ग्रंथ का संपादन और प्रकाशन कराया, हम सबकी ओर से बस देश राज को बहुत बहुत बधाई, बहुत बहुत आशीर्वाद, बहुत बहुत मंगल कामना। प्रार्थना भगवान से देश राज को इतनी शक्ति दें कि वो साल में 5 ग्रंथ के सेवा कर इदानीं लोकार्पणाय विनिवेद्यन्ते सर्व। ठीक है। लोकार्पणाय जी स्क्रीन् मध्ये तत्र दर्शनीयम् इति विभावयामि। इदानीं अस्माकं कुलपतीनां करकमलयोः माध्यमेन ग्रन्थस्य माधवमहिमाख्यस्य लोकार्पणम् अभूत् इति तत्र धन्यवादः।
इदानीम् अहं ये उत्सवमूर्तयः सन्ति अस्माकं मध्ये माधव मुरलीधर देशपाण्डे वर्याः तान् तत्र प्रार्थयामि यत् ते स्वकीयम् अभिनन्दनप्रतिवचनं वचनानि अत्र उपस्थापयन्ति। सर्वेभ्यो नमो नमः। ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनाम् अवित्री अवतु चोदयित्री सुनृतानां चेतन्ती सुमतीनां यज्ञं दधे सरस्वती प्रचेतयत केतुना धियो विश्वा विराजति। ओम किमहं वदामि। कालिदासेन उक्तं न खलु तत् वाच्यं वधू बन्धुभिः। अद्य अस्य पुस्तकस्य प्रकाशन समारोहे आदौ स्वर्गीयेभ्यः श्रीमद्भ्यः रमाकान्त शुक्ल महोदयेभ्यः प्रणतिततयः धन्यवादाश्च वितीर्यन्ते। तैरेव अस्य अभिनन्दन ग्रन्थस्य प्रकाशनं भविता इति उद्घोषितं श्रीमतः वत्स देशराज शर्मणः सम्पादकत्वञ्च उद्घोषितं। स्मरामि तदानीं वत्स देशराजः 22 वर्षः युवा आसीत् इति सर्वैरवधेयम्। श्रीमतां रमाकान्त शुक्ल महोदयानां रसिकत्वं विद्वत्वं सहृदयत्वं विना अस्य ग्रन्थस्य प्रकाशनं कथं स्यात्। तेषाम् आशीषः शुभकामनाश्च मयि वर्तन्ते इति अहं प्रत्येमि। अनन्तरम् अद्य अस्मिन् समारोहे विशिष्टं स्थानं भूषयतां श्रीमतां मुरली मनोहर पाठक महोदयानां, श्रीमतां विष्णुकान्त महोदयानां, श्रीमतः दण्डपाणेर आचार्यस्य, श्रीमतः सुबोध कुमार मिश्र भागवती महोदयस्य, श्रीमतः ऋषिराज पाठक महोदयस्य, श्रीमतः अरविंद कुमार तिवारी महोदयस्य, श्रीमतः कल्लिडै कुरिच्चि विश्वनाथन कृष्णन महोदयस्य, श्रीमत्याः राधा ब्लिंडरमन महोदयायाः सा तु मम शिष्या वर्तते। मम भगिन्याश्च अनुरण्यं सर्वथा प्रकटीकरोमि। एतावतीं मां प्रति सद्भावनां विना अयं शुभाभिनन्दन समारोहः असम्भवी इति मन्ये। अस्मिन् अवसरे मम गुरून् कथं विस्मरेय। उच्यते शिष्य प्रकर्षो यशसे गुरूणां। गुरूणां स्कन्धे उपविश्यैव मया किमपि अवलोकितं तदेव अहं शिष्येभ्यः वितरामि। श्रीमद्भिः वामन शास्त्री भागवत महोदयैः अहं 12 वर्षाणि यावत् संस्कृतं व्याकरणं च पाठितः। अद्यापि स्मरामि। रामा रामो रामः इति आरभ्य परिभाषेन्दुशेखरं प्रौढमनोरमाम् एते सर्वे अध्यापितवन्तः। अहं कतिपयानि वर्षाणि तत्रैव गत्वा ग्रन्थालये एव अस्वपम्, यथा तेषाम् अध्यापनं सुकरं भवेत्। श्रीमद्भिः नरहर नारायण भिडे महोदयैः
असिधाराव्रत सदृश तीव्रतया मया संस्कृत अध्ययनं कारितम्। यदि तव एकमपि उत्तरम् असाधु स्यात् तर्हि गृहं गन्तव्यम्, मम पुरस्तात् पुनः नागन्तव्यम् इति तेषां दुर्धरा आज्ञा आसीत्। श्रीमद्भिः प्राचार्य शिवराम दत्तात्रेय जोशी महोदयैः पुण्यपत्तन विश्वविद्यालये अहं व्याकरणं पाठितः। प्रतिदिनं तेषां गृहं गत्वा मया महाभाष्यं, परिभाषेन्दुशेखरः, वाक्यपदीयम् इत्येते ग्रन्थाः अधीताः। श्रीमद्भिः प्राचार्य रामचंद्र नारायण दांडेकर महोदयैः पुण्यपत्तन विश्वविद्यालये वेदाध्ययनस्य नवीना दृष्टिः प्रदत्ता। श्रीमतां प्राचार्य जॉर्ज कार्दोना महोदयानाम् उपकारं कथमहं विस्मरेयम्। अद्यापि क्वचित् अहं सम्भ्रान्तः व्याकरणे तान् दूरध्वनिद्वारा प्रश्नं करोमि, ते च तस्य निराकरणं कुर्वन्ति। अद्यापि मम PhD प्रबन्धस्य मार्गदर्शनं तैः कृतम्। जॉर्ज कार्दोना महोदयानां ये गुरवः प्राचार्य पॉल थीमे महोदयाः, ते अपि कञ्चित् कालं फिलाडेल्फिया नगरम् आगताः आसन्। तेषां सविधे अपि कञ्चित् कालं मया अध्ययनं कृतम्। व्याकरणस्य इतिहासदृश विश्लेषणं कथं कर्तव्यम् इति प्राचार्य थीमे महोदयैः अहं पाठितः। एतेषां गुरूणां प्रयत्नैरेव किञ्चित् ज्ञानं प्राप्तवान् अहं। मम शिष्येभ्यः तत् अद्यावधि वितीर्य मम जीवितस्य कृतार्थतां प्राप्तुं प्रयते। यथा महाकविः भर्तृहरिः, यदा किञ्चित् ज्ञोऽहं विप इव मदान्धः समभवं तदा सर्वज्ञोऽस्मीति अभवत् अवलिप्तं मम मनः। यदा किञ्चित् किञ्चित् बुधजनसकाशात् अवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। इतः परं किं वक्तव्यम्। मम 15 वर्षे मया संस्कृतकाव्यरचनायां प्रयत्नः आरब्धः। अस्मिन्नेव ग्रन्थे यानि काव्यानि वर्तन्ते तत्र आदौ लिखितानि काव्यानि, तत्र मम वयः 15 वर्षाणि आसीत्। तदानीं श्रीमद्भिः नरहर नारायण गुरु भिडे गुरुभिः महत् प्रोत्साहनं दत्तं। मदीय काव्यरचनायां यत्र किञ्चित् अशुद्धम् आसीत् तस्य निराकरणं कथं विधेयम् इति तैरेव कथितम्। फर्ग्यूसन् महाविद्यालये प्राचार्येण मोहन धडफळे महोदयेन अपि अहं काव्यरचनायां प्रचोदितः। तदानीं तैः श्रीमतां हरिवंशराय बच्चन महोदयानां मधुशालाया पुस्तकं मह्यं प्रदत्तम्। अस्य काव्यस्य संस्कृतानुवादं भवान् करोतु इति अहम् आदिष्टः। तदानीं मया मधुशालायाः अनुवादः संस्कृते कृतः। स च संस्कृतप्रतिभा पत्रिकायां तदानीन्तनेन सम्पादकेन श्रीमता प्राचार्य वेंकट राघवन महोदयेन प्रकाशितः आसीत्। एवं बहूनि
मदीयानि काव्यानि काव्यानुवादाश्च तदानीं प्रकाश्यं गतः। मम अमेरिका आगमनात् उत्तरं मम काव्यरचना प्रयासः स्तब्ध इव जातः। यतः तत्र कोऽपि श्रोता नासीत्। संस्कृतं येऽपि पठन्ति अत्र तेऽपि संस्कृतकाव्यरचनां कर्तुं न शक्नुवन्ति। यदि अहं काव्यं पठामि तर्हि तस्य अर्थं तत्क्षणं न जानन्ति। शब्दकोशं गृहीत्वा प्रतिशब्दं कः अस्य अर्थः इति विचिन्त्यैव संस्कृतशब्दानां संस्कृतकाव्यानाम् अर्थः अत्रत्यैः शिष्यैः प्रायः ज्ञायते। श्रोतॄणाम् अभावात् मम काव्यरचना स्तब्धा जाता। किन्तु गच्छता कालेन यदा अन्तर्जालद्वारा श्रोतॄणाम् उपलब्धिरभवत् तदा मया पुनः काव्यरचनायां यत्नः आरब्धः। बहूनि च काव्यानि अन्तर्जालद्वारा प्रकाशनद्वारा वा प्रकटीकृतानि। एकं मम काव्यं पुण्यपत्तनिकम् इति वर्तते। पुण्यपत्तने यादृशी अवस्था वर्तते ताम् उद्दिश्य विनोदात्मकं किमपि काव्यं मया एकदा विमानयात्रां कुर्वता भारतात् अमेरिकां प्रत्यागच्छता मया विमाने सीदता तत्रैव लिखितं 50 श्लोकात्मकं काव्यं तत्रैव मया लिखितमासीत्। अधुना मम मनः कृष्णभक्तिपरिप्लुतं तदीयगुणवर्णने प्रतिदिनं रमते। जानन्ति भवन्तः मम नाम माधव इति, मम पितुः नाम मुरलीधर इति, मम पितामहस्य नाम वासुदेव इति, तस्य पितुः नाम रामचन्द्र इति, तस्य पितुः नाम कृष्ण इति। एवं वंशपरम्परया कृष्णनामान्येव सर्वाणि वर्तन्ते। कृष्णभक्तिः अस्माकं गृहे आसीदेव। अधुना अहं श्रीमतः वत्सदेशराजशर्मणः आन्दरण्यं प्रकटीकरोमि। तस्य अखण्डितैर्यत्नैर्विना अस्य ग्रन्थस्य प्रकाशनं न शक्यमासीत्। जानाम्यहं कियान् यत्नः अनेन कृतः। तद्वदेवाहं देववाणी परिषदः अपि श्रीमतः ऋषिराजपाठकमहोदयस्यापि आन्दरण्यं प्रकटीकरोमि। सर्वेषां भवतां मां प्रति यः स्नेहः प्रकटीकृतः सर्वैः स एव मां काव्यरचनायां प्रवर्तयति। पुनरेकवारं भवतां सर्वेषाम् आन्दरण्यमहं प्रकटीकरोमि। सर्वेभ्यः प्रणतिततीः वितीर्य विरमामि। धन्यवादः सर्वेभ्यः। अस्माकं तत्र निवेदनं स्वीकृत्य ये सर्वेपि सम्प्राप्ताः विद्वांसः ये सम्प्राप्ताः सन्ति तेषां प्रति अहं वैदिकगण एवं देववाणी परिषत् दिल्ली पक्षतः कार्तज्ञं प्रकाशयामि। एवं एवमेव आचार्याणां सन्निधिः निरन्तरं प्राप्तव्यम् इति विनिवेद्य स्वकीयां वाचं विरमामि। नमो नमः। धन्यवादः।
इदानीं संयोजकाः आचार्याः वत्सदेशराजमहोदयाः किमपि वक्तव्यं वा? ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादाः। सर्वेभ्यो नमो नमो नमः। नमो नमः। नमः। सर्वेभ्यो नमो नमः।